सभापतिभ्यश्च वो नमो नमो अस्मेभ्यो सभापतिभ्यश्च वो नमः व्याधिनीभ्यो विद्यन्तेभ्यश्च वो नमो नमः पुराभ्यश्च नमो स्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो बुद्धाय च संवृद्धते च नमो अग्र्याय च प्रथमाय च नमो आसवे साध्याय च नमः शीघ्र्याय च शीभ्याय च नमः ऊर्ध्याय च अपस्कन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च कर्जाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय पुत्र्याय च नमः सोभ्याय च प्रतिशत्याय च नमो याम्याय च क्षेम्याय च नमो उर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरताय च नमः शूराय च विद्यते च नमो वर्मिणे च वरुणिने च नमो बिल्मिने च कवचिने च नमः सुराय च सुरसेनाय च नमो दुर्गाय च करण्याय च नमो दुर्गाय च प्रहिताय च नमो निषङ्गिने च नमः स्वाहाय च धर्मणे च नमः सुध्याय च वध्याय च नमः काट्याय च दीप्याय च नमः सोध्याय च नमो नाभ्याय च वैष्णवाय च नमः कूप्याय च मध्याय च नमो मध्याय च मध्याय च नमो मेघ्याय च च नमः ईक्रियाय च दभ्याय च नमो आभ्याय च रेष्म्याय नमो वास्तव्याय च वासुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अग्नाय च नमः शङ्गाय च वर्मणये च नमः उग्राय च भीमाय च नमो अग्रे पदाय च दूरे पदाय च नमो नन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवराय च नमः दीप्याय च तुल्याय च नमः पार्याय च वार्याय च नमः प्रकरणाय च उत्तरणाय च नमः आचार्याय च आचार्याय च नमः सत्याय च गैर्याय च नमः श्रीकत्याय च प्रभाग्याय च नमः गिरिण्याय च प्रपत्याय च नमः गिरुंशिलाय च क्षयनाय च नमः प्रपत्तिले च वृत्तये च नमो घोष्याय च नमः कल्प्याय च येक्ष्याय च नमः काक्ष्याय च परेक्षाय नमो हृदयाय च नमः पागुंसभ्याय च रजस्याय च नमः शुष्याय च नमो नोभ्याय च नभ्याय च नमः ऊर्ध्याय च नमः पर्याय च वर्णसभ्याय च नमो भगवानाय च नमः गिरे च प्रगिरे च नमो भगिरेभ्यो देवानाभ्यो नमो विक्षीणकेभ्यो नमो विसिंहकेभ्यो नमः आयुर्वेभ्यो नमः आमीवत्येभ्यः द्रावेरमन्दस्पते दरिद्रन्नीललोहिता येषां पुरुषाणामेषां पशूनां माधेर्मारोमो येषां किञ्चनामवत् या ते रुद्रशिवा तनो शिवा विश्वागवेषति शिवा रुद्रस्य वेषति तया नो मृडजीवसे इमागुं रुद्राय तपसे कवर्तिने जयद्वीराय प्रवरामहे मधुं विश्वं पुष्टं रामे ஒரு 30 நிமிஷம் 30 செகண்ட் सहस्राणि सहस्रता बाहुगोस्तव हेतयः आसामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रशो ये रुद्रा अधिभूम्याः तेषां सहस्रयोजने वदन्तानि धन्वसि अस्मिन् महत्यन्तमे दरिक्षे भवारि नीलग्रीवाश्रिकण्ठाः सर्वाक्षमाचलाः नीलग्रीवाश्रिकण्ठादिवगुं रुद्रामुपश्रुताः ये वृक्षेषु सस्मिञ्जला नीलग्रीवाभिलोभिताः ये भूतानामधिपतयो वृषिकासक्तवर्तिनः ये अन्येषु विविध्यन्ति पात्रेषु विवतो जनानि
नमो रुद्रेभ्यो ये पृथिव्यां ये अंतरिक्षे ये दिव्येषामन्नं बालो वर्षमिदमस्तेभ्यो दश प्राचेभ्यो दक्षिणा दश प्रदेशेभ्यो देशेभ्यो सोमवास्तेभ्यो नमस्ते नो प्रणयन्तु देयं निष्ठोयच्छनोद्वेष्टिदं भोजं ते ददामि हेमलं विजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिदवन्दनान् मृत्योर्मुखीयमामृतात् यो रुद्रो अग्नव्यो अक्षयो वीर्यो रुद्राविष्णाभुवने उभे तस्मै रुद्राय नमोऽस्तु नमस्ते